पतये नमः नमो वञ्चते परिवञ्चते स्थायोनां इति परिवञ्चते स्थायोनां पतये नमः नमो नमः निचेरवे परिचराय इति निचेरवे परिचरायारण्यानां परिचराय अरण्यानां पतये नमः नमो नमः सृकाविभ्यो जिघागं सद्भ्यः इति सृकाविभ्यः जिघागं सद्भ्यो मुष्णता इति जिघागं सद्भ्यः मुष्णतां पतये नमः नमो नमः असिमद्भ्यो नक्तं इत्यसिमद्भ्यः नक्तं चरद्भ्यः चरद्भ्य इति चरतोभ्यः पतये प्रकृन्तानामिति प्रकृन्तानां नमः नमो नमः उष्णीषिणे गिरिचराय गिरिचरायेति गिरिचराय पतये नमः नम इषमद्भ्यः इषमद्भ्य इति इषमतोभ्यः धन्वावेभ्य इति धन्वावेभ्यः ओ नमः नम आतन्वानेभ्यः प्रतिदधानेभ्यः आतन्वानेभ्य इत्यातन्वानेभ्यः प्रतिदधानेभ्य इति प्रतिदधानेभ्यः ओ नमः नम आयच्छद्भ्यः आयच्छद्भ्यो विसृजद्भ्यः विसृजद्भ्यश्च नमो नमः अस्यद्भ्यो विद्यद्भ्यः विद्यद्भ्यश्च चवः नमो नमः नम आसीनेभ्यश्च यानेभ्यः चवः नमो नमः स्वपद्भ्यो जाग्रद्भ्यः जाग्रद्भ्यश्च चवः नमो नमः तिष्ठद्भ्यो धावद्भ्यः धावद्भ्यश्च चवः नमो नमः सभाभ्यः सभापतिभ्यः सभापतिभ्य इति सभापतिभ्यः वो नमः नमो अश्वेभ्यः अश्वपतिभ्यश्च चवः नम इति नमः व्याधिनेभ्यो विविध्यन्तेभ्यः विविध्यन्तेभ्यश्च चवः नमो नमः गणाभ्यस्तृगं हतेभ्यः चवः नमो नमः कृत्सेभ्यो कृत्सपतिभ्यः कृत्सपतिभ्य इति कृत्सपतिभ्यः वो नमः नमो व्रातेभ्यः व्रातपतिभ्यश्च चवः नमो नमः गणेभ्यो गणपतिभ्यः गणपतिभ्य इति गणपतिभ्यः वो नमः नमो विरूपेभ्यः विश्वरूपेभ्यः विरूपेभ्य इति विरूपेभ्यः विश्वरूपेभ्य इति विश्वरूपेभ्यः वो नमः नमो महद्भ्यः क्षुल्लकेभ्यः महद्भ्य इति महतोभ्यः चवः नमो नमः रथेभ्यो रथेभ्यः रथेभ्यश्च वो नमः नमो रथेभ्यः रथपतिभ्यश्च चवः नमो नमः सेनाभ्यः सेनानिभ्यः सेनानिभ्य
सेनानीभ्यः नमः नमः नमः